प्रज्ञापरसुखम्। विघ्नं निघ्नन्ति सकलं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषम्। पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायनोवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणम्। स्तुवं तर्कं कमर्चन्दं प्राप्नुयुर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्मोवाच। जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषः सततोदितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम्। ध्यायन् स्तुवन् नमस्यश्च यजमानस्यमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवं नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्माणां लोकानां कीर्तिवर्धनं लोकदातं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स वै रक्षेण सदा। परमं यो महत्तेजः परमं यः पराक्रमः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। देवतं देवतानां च भूतानां यो व्ययपिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूभृते विष्णोर्नाम सहस्रं मे शृणु भयावहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूभृते। विष्णुनाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दो अनुष्टुप् तथा देवो भगवान् देवकीसुतः। अमृतांशुर्भवो बीजं शक्तिर्देवकीनन्दनः। कृशामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता। अंशुद्भवो भानुरुति बीजं देवकीनन्दन शक्तिः उद्भवक्षोभणदेव इति परमो मन्त्रः। शङ्खवृन्नन्दकी चक्री चिकीलकं शार्ङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपन्नीरक्षोभ्य इति नेत्रं सामदस्सामेति कवचम् आनन्दं परब्रह्मेति योनिः सुदर्शनकाल इति दिग्बन्धः। श्रीविष्णुः इति ध्यानं। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां माला कृत्वा। मौक्तिकैर्मण्डिकाङ्गः। शुभ्रैरभ्रैरतभ्रैरुपरिशिविरिशिरैर्मुक्तपीयूषवर्षैः आनन्देन मुनियादारिणर्मुकुन्दः भूपालौ यस्य नवीर्यासुन्यश्चन्द्रसूर्यौचनेत्रे कर्णावासाशिरोमुखमपि अनुजस्य वायुर्मतिः अन्तःसंस्तस्य दुष्मन्गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं कनकसदृशमेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिगण्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेषवासं श्रीवत्साङ्गं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। स्वसंयुगचक्रं कुण्डलं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णोर्वषत्कारो भूतभव्यभवत्प्रभुः भूतभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो चर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्तानुर्भूतादिर्नितिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयम्भू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेश पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्वष्टः सविष्टः सवीरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रदर्दनः प्रभोतस्त्रिगुप्ताम पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञकृतिरात्मवान् सुरेश शरणं शरण विश्वरेता प्रजाभवः असंवत्सरो व्यालप्रत्यसर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा समितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनि शुचिश्रवा अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्वानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः विष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांसुरमोघसुजिरोषितः अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेदो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः श्रीमान् अमेयात्मा महाधृतिर् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिदमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्धिमान् शिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरार्यः गुरुर्गुरुतमो धाम सत्यः सत्यः पराक्रमः निमिषो अनिमिषस्वग्वी वाचस्पतिरुदारतिः अग्रणीर्ब्राह्मणः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षसहस्रपात् आवर्तनो निवृतात्मा संवृत सम्प्रमर्दनः असंवर्तको वह्निरनिनोदनीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सकृतः साधुर्ज नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थ सिद्ध सङ्कल्प सिद्धिदः सिद्धिसाधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुजोर्धरो वाग्मी महेन्द्रो वसुदो वसुः रूपो बृहद्रूपशिविविष्टप्रकाशनः ओजस्तेजोद्युतिधरः प्राक्षात्मा प्रतापनः रुद्रस्वक्षाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अनुतांशुद्भवो भानुशशबिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पवनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित् ईशो विशिष्टशिष्टेष्ट शिखण्डी नवशो वृषः क्रोधः क्रोधकृद्वार्ता विश्वबाहुर्महीधरः अच्युतप्रच्युतप्राणप्राणदो वासवानुजः अप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारहस्तारुशोरशौर्यजनेश्वरः औषधं सदावर्तपद्मी पद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत् महद्निर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सरभो भीमः समयज्ञो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभनो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परादिपरमस्पष्टस्तुष्टः पुष्टः सुवेक्षणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमहां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भः शत्रुघ्नो व्यातु वायुवक्षजः ऋतुसुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्तारः प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविस्तोभुर्मयो महामकः नक्षत्रक्षत्रिश्यामक्षामसमीयनः। यज्ञ महेश क्रतुः सदा गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापनस्वसो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगो धर्मकृत् धर्मी सदक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता विप्रलक्षणः गभस्तिनेमि सत्त्वस्तसिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपितिर्गोप्ता ज्ञानगाम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतव सोमः पुरुषोत्तमः विनायो जय सत्यसन्तो दासपतिः जीवो विनयः साक्षी मुकुन्दो मितविक्रमः अम्बोनिरनन्तात्मा महादर्शोऽङ्गतः अजो महार्हस्वाभाव्यो जितमित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्पृशसादाक्षो महाशृङ्गकृताङ्गकृत् महावराहो गोविन्द सुषेण कनकाङ्गतिः गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो जितकृष्णो दृढशङ्कर्षणोचितः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सविष्णुर्गतिसत्तमः सुधन्वा कन्दपरशुर्दारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः कृशामासामदसामनिर्वाणं भेषजं विषक् संन्यासकृत्समस्यान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीधः श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयश्रयः स्वच्छस्वन्दसतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वतश्चासुर्मनीषः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मान् अर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरात्मा प्रद्युम्नो मितविक्रमः कालनेमि महावीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहाहरिः कामदेवः कामपालः कामी काकर्तुरागमः अनिर्देश्य वपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महायज्ञमहारदः महाक्रतुर्महायज्ञ महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिमनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासश्यामुनः भूतावासो वासुदेवः सर्वाशून्ययो नरः दर्पः दर्पदो दृप्तो दुर्गरो ताम्बराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान्। अनेकमूर्तिरव्यक्तः सतमूर्तिः सताननः। एको नैकः किं यत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गतिः। वीरः विषमशून्यो वृथाशीरशरश्चलः। अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेधजो धन्यः सत्यमेधाधराधरः। तेजो विशोधुजिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशिल्पकराग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरादिः। शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाचशनशृङ्गी जयति सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्वभावीश्वरेश्वरः। महागतो महाकर्तो महाभूतो महानिधिः। कुन्दरकुन्दरो पर्जन्यः पावनोऽनिलः। अमृताशो मृतवपो सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतामनः। यं क्रोधो तुङ्गरश्चानुरान्तरिसूदनः। Let's do this again, okay? सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतामनः। न्यग्रोधो तुङ्गरश्वत्तश्चानूरान्ध्रनिषूदनः। सहस्राक्षिः सप्तजिह्वः सप्तैका सप्तवाहनः। अमूर्तिरणगोचिन्त्यो भयकृद्भयनाशनः। अनर्गलस्पृशस्थूलो गुणगुणो महान्। अतुलस्वतुलस्वास्य प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणश्रामः सुवर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो रमतिरागमः। अपराजितसर्वसहो नियन्त्रा नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अनिन्द्राय प्रियार्हो न प्रियकृत्प्रीतिवर्धनः। विहाय सकृज्योतिः सुरुचिर्हुतबुद्धिभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुक्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः। सना सनातनतमः कपिलः कपिलव्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरं कुण्डली चक्री अरौद्री कुण्डली चक्री विक्रमूर्तिगजासनः। सप्ताधिकः सप्तषष्टः सर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणः शमिनावरः। विद्वत्तमो वीतभयपुण्यश्रवणकीर्तनः। उद्धारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपोऽनन्तश्रीजितबन्धुर्भयापरः। चतुर्दशो गलीयात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीशवीरो चिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। पुष्पवासप्रजागरः। उग्रसदाशास्य प्रणवप्रणः। प्रमाणं प्राणनिलय प्राणकृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरागतः। भूर्भुवस्वस्तरोत्सारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्ञा यज्ञाग्रो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुक् यज्ञसाधनः। यज्ञातकृत्यज्ञगुह्यमन्नमन्नाद एव च आत्मयोनिः स्वयं जातो वैकानः सामगायनः देवकीनन्दनः स्रष्टा क्षितिशः पापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गदम्बा गदाधरः गदाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधो ॐ नमः इति। वनमाली गणेशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। वनमाली गणेशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। वनमाली गणेशाङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु। श्रीवासुदेवो विरक्षतु ॐ नमः इति। उत्तारणस्य विष्णुवाच इति कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयात् नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेण च मानवः। वेदान्तको ब्राह्मणश्च क्षत्रियो विजयी भवेत् वैशोधनसमृद्धस्य सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजाली प्राप्नुयात् प्रजा। भक्तिमान् यः सदोत्ताय शुचिस्तगतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशं प्राप्नोति विपुलं याति प्रागाम्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोति अनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगो द्युतिमान् बलरोगो गुणान्वितः भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः रोगात् मुच्यते रोगात् भक्तो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येत पनापदः दुर्गानतिकरस्यासो पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवशयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्मं मृत्युजरायादि भयं नैवोपजायते इमं स्तवमदीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ति गतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्च चन्द्रार्कनक्षत्रं दिशो पूर्वमहोदयी वासुदेवस्य वीरेण विदुतानि महात्मनः ससुरासुरगन्धर्वं सयक्षो राक्षसं जगत्प्रसेवर्तदेकं कृष्णस्य सचराचरम् इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारप्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः देव महाभूतानि दातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं भूतं त्रिलोकान्याप्य भूतात्मा भूते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पदेत्यैक्षत् पुरुषश्रेयः प्राप्तुं सुखानि च विश्वेश्वरमयं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न यान्ति पराभवं न यान्ति पराभवम्। ॐ नमः इति। अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तमा भक्तानामनुरक्तानां त्राता मम जनार्दना। श्रीभगवानुवाच यो मां नाम सहस्रेण श्रोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव संशयः स्तुत एव न संशयो नम इति। व्यास उवाच वासना वासुदेवस्य वासितं ते जगत्त्रयम् सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु ते ॐ नमः इति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नामसहस्रकम् पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। राम नाम वरानन ॐ नमः इति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमः ॐ नमः इति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ता विषण्णाशिशिराश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्तनारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय समर्पयामि। इति श्री विष्णु दिव्य सहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ तत्सत्। அடுத்து.